एके चो भयादतः गावो हयज्ञरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यधदुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहो कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्योदजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिधः सोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्।